मृगालः वनं गच्छति सः वनं गच्छति अत्र पश्यति किमपि न लभते तत्र पश्यति किमपि न लभते इतोऽपि पश्यति किमपि न लभते शान्तः जायते कृशा जायते तस्य शान्तः जायते कृशा जायते किञ्च करोति सः किञ्च करोति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति किमपि न लभते शान्तः जायते कृशा जायते तस्य शान्तः जायते कृशा जायते किञ्च करोति सः किञ्च करोति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसा जायते अनुक्षणं तन्मुखे रसा जायते एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति किमपि न लभते शान्तः जायते कृशा जायते तस्य शान्तः जायते कृशा जायते आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सः फलायते इत्येवं कथयति सः फलायते।